हरिः ओम्। सर्वेभ्यः नमस्कारः। अन्यः मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्येनघागुणोः सेव्यतामक्षयो धीराः सर्श्रिये चामृताय च। आम्, फलकं दर्शयामि। महोदय, गतसप्ताहस्य ध्वनिमुद्रणं। निश्चयेन मान्यः, अद्य दास्यामि अथवा श्वः यावत् दास्यामि। तदपि अस्तु। दास्यामि। अद्यतनपाठस्यापि दद्मः। किञ्चित् व्यस्तता आसीत् मम। अस्तु अस्तु, तत् धन्यवादः। निश्चयेन दास्यामि। तत् सर्वं सुरक्षितमस्ति मम सङ्गणके, परन्तु यूट्यूब् मध्ये स्थापनीयं। ततः दास्यामि, लिङ्क् दास्यामि अवश्यम्। अस्तु, मङ्गलं जातं खलु। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणः सेव्यतामक्षयोभिरा सर्श्रियेचामृताय च। आम्, नवमः पाठः अस्माकं क्रमे प्रवृत्तः। तत्र आदित्यविश्ववसवस्तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवताः इति अस्मिन् गणानां देवानां ये गणाः सन्ति तेषां गणानां प्रतिगणं यन्मुख्यं नाम भवति तस्य नाम्नः अस्माभिः अर्थः, तस्य व्युत्पत्तिदृष्ट्या चिन्तनम्, एतत् सर्वं विस्तरेण कृतम्। अस्माकं क्रमे अधुना दशमः पाठः आरब्धः भवति। अत्र कश्चन विशेषः पठनीयः अस्ति। दशदेवयोनयः भवन्ति। कोऽपि प्रविशति पुनः। दशदेवयोनिः, देवानां योनिविशेषः ते अस्मिन् श्लोके परिगणिताः वर्तन्ते। एकक्षणम् अहम् इतः दर्शयामि। एतत् दृश्यते खलु मान्यः? दृश्यते महोदय। तर्हि आम्, दशश्लोकः, एकादशः श्लोकः पठनीयः अस्ति। अत्र दशविधाः देवयोनयः नाम देवानां प्रकारविशेषाः उच्यमानाः सन्ति। विद्याधरोऽप्सरो यक्ष रक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकः सिद्धो भूतोऽमी देवयोनयः इति। बहुवचनत्वेन निर्देशः क्वचित् दृश्यते। यथा विद्याधरः, विद्याधरः इति अस्ति। अप्सरा, अप्सरः एकवचनेनैव समासे अस्ति। विद्याधरश्च अप्सराश्च यक्षश्च रक्षश्च गन्धर्वश्च किन्नरश्च एतेषाम् इतरेतरयोगद्वन्द्वः अस्ति। विद्याधरोऽप्सरो यक्ष रक्षो गन्धर्व किन्नराः पिशाचः गुह्यकः सिद्धः भूतः अमी। अमी अर्थात् एते। अदसशब्दस्य प्रथमाविभक्तेः बहुवचने अमी इति रूपं भवति। देवयोनयः एते एते कति सन्ति? दश। इमाः दश देवयोनयः वर्तन्ते। सम्यक्, तर्हि एकमेकं पश्यामः। विद्याधरः, तर्हि तत्र एषः कथयति विद्याधरोऽप्सरो इति पाठः। ग्रन्थकारः कथयति विद्याधरोऽप्सरो, विद्याधरोऽप्सरो, एष एव पाठः अस्ति खलु मूले, सत्यम्।
विद्याधराप्सरा इति पाठः नास्ति। क्वचित् पाठः तथापि दृश्यते इति अस्य भावः। विद्याधरः इति पृथक्, अप्सराः अप्सराः अप्सरस् इति शब्दः भवति मूलतः, सः शब्दः च अत्र भिन्नः वर्तते। हा, तर्हि किं कथयति? विद्यायाः धरः, पश्यन्तु अत्र विद्यायाः धरः इति, विद्यायाः धरः, विद्याधरः भवति। धरति इति धरः, धृ धृ इति धातुः भवति धारणार्थकः, तस्मात् अच् प्रत्ययः भवति, पचाद्यच्। न न न, तथा नास्ति। धर इति शब्दः पृथक्तया एव अत्र साधितः वर्तते। विद्यायाः धरः इति उच्यते। तर्हि धरः विद्याशब्दः पृथक् अत्र साधनीयः, धरः शब्दः पृथक्तया साधनीयः, नाम उपपदसमासः नास्ति एषः। विद्यां धरति इति विद्याधर इति तथा न, विद्यायाः धरः विद्याधरः इति अस्ति। तर्हि आम्, प्रकृते विद्याशब्दं यदि वयं पश्यामः तर्हि अत्र संज्ञायां समजनिषद इति एकं सूत्रं वर्तते। क्षणम् एकम्। स- स- समजनिषद निपत मान विद, विद धातुः अस्ति अत्र, पश्यतु। मनविद श्विङ् शिङ् घ्रिङ् न, अनेन क्यप् प्रत्ययः भवति, पश्यतु। समजादिभ्यः स्त्रियां भावादौ क्यप् स्यात्, स च उदात्तः संज्ञायां, पश्यन्तु। विदन्ति अनया विद्या, सिद्धान्तकौमुद्यामपि उदाहरणं दत्तमस्ति। तर्हि विद् धातोः क्यप् भवति, क्यपः य अवशिष्यते, क्यपः कित्वा अथ लघुपदगुणः न भवति। तर्हि विद् य विद्या, ततः अजाद्यतष्टापित्यनेन टाप् भवति, विद्या इति रूपम् अत्र सिद्धं भवति। धरति इति धरः, धरति इति धरः, तर्हि षष्ठी समासः क्रियते, विद्यायाः धरः विद्याधरः, तावदेव। धारकः इति भावः। विद्यां धरति इति न क्रियते। कुतः न क्रियते इति चेत् तत्र कथ्यते, विद्यां धरति इति मुकुट आह, नाम कश्चन मुकुटाचार्यः अस्ति, सः एवम् अत्र अ, विग्रहं करोति। तन्न सम्भवति। किमर्थं न सम्भवति? पचाद्यचः, नाम नन्दिग्रहिपचादिभ्यो लुनिन्यचः इत्यनेन यः अच् विधीयते, अपवादत्वात् णः, अत्र मिस्प्रिण्ट् जातमस्ति अत्र, यदि यं योजयन्तु अत्र, अपवादत्वात् णः नाम णप्रत्ययः केन भवति? कर्मण्येन। सिद्धान्तकौमुद्यां यदि कृद्दन्तप्रकरणं पठन्ति भवन्तः, तत्र विचारः अस्ति एषः। साक्षात् विद्याधरशब्दमादाय एव तत्र दीक्षितेन विचारः कृतः अस्ति। तर्हि अ, यदि अत्र विद्यां धरति इति उपपदसमासः स्वीक्रियते, तर्हि अच् प्रत्ययस्य अपवादः अण् इति उपतिष्ठते। यदि तु अण् स्यात् तर्हि विद्या धृ अण् इति अवस्थायां तत्र वृद्धिः स्यात्। यथा कुम्भं करोति इति कुम्भकारः इति अस्ति खलु, कृ इत्यस्य ऋ स्थाने आर् इति भवति, तद्वत् विद्यां धरति इति विद्याधारः इति भवेत् अनिष्टं रूपम्। अतः एवम् उपपदसमासाश्रयणेन एषः प्रयोगः साधयितुं न शक्यते, अनिष्टरूपं भवति। अतः विद्यां धरति इति अत्र वक्तुं न शक्यते, विद्यायाः धरः इति वक्तव्यम्। अतः विद्यायाः धर इति उक्ते सति विद्याशब्दः पृथक्तया व्युत्पादनीयः, धरः शब्दः पृथक्तया निर्मातव्यः, उभयोः षष्ठीसमासः करणीयः, तदा विद्याधरः इति रूपं सिद्धं भवति इति कौमुदी ग्रन्थस्य विचारः। तस्य पुत्रः अपि अत्र, तस्य पुत्रेण अपि अत्र लिखितः वर्तते, नाम तद्ग्रन्थस्य एव एषः विचारः भवति। विद्यायाः किं कथ्यते? गुटिकाञ्जनादि विषयिण्याः, न? विद्या का? गुटिकाञ्जनादि विद्या, गुटिकाञ्जनादि विषयिणी विद्यायाः अस्ति। गुटिका नाम मेडिसिन् भवति खलु, गोलिका दीयते आयुर्वेदे। तर्हि गुटिकया नाम मेडिसिन् द्वारा, अञ्जनादिभिः
अञ्जनम् अपि तत्र आयुर्वेदे चिकित्साविशेषः भवति। तादृशविद्यानां धारकाः अथवा तादृशगुटिकादिविद्याः धरन्ति, विद्यायाः धारकाः धराः एते भवन्ति केचन, तेऽपि देवानामेव कश्चन प्रकारः अस्ति। तर्हि वस्तुतः गुटिकादीनां ज्ञानं केषां भवति, वैद्यानां भवति। अतः ते वैद्याः विशेषेण नाम देवस्य एव योनिषु अन्तर्भवन्ति, ते वैद्याः अथवा ये केऽपि आदिशब्देन अन्याः विद्याः अपि अत्र ग्राह्याः, यैः विशिष्टा याः कस्याश्चित् विद्यायाः धारणं कृतं वर्तते ते विद्याधराः भवन्ति। विद्याश्च अनन्ताः। तत्रापि परा अपरा इति भेदेन द्वैविध्यं तत्र भवति। अतः कस्यापि विद्यायाः ये धारकाः सन्ति, धराः सन्ति, ते विद्याधराः भवन्ति। तेऽपि देवानामेव एकः प्रकारः, प्रकारे अन्तर्भवन्ति, अथवा देवानामेव सा काचित् योनिः अस्ति, का विद्याधरः इति। आम्। अप्सरः ये प्रथमस्य शब्दस्य अर्थः ज्ञातः विद्याधर। अप्सरस्, अप्सरस् इति मूलतः शब्दः भवति। कथं रूपाणि भवन्ति? अप्सराः, अप्सरसौ, अप्सरसः, एवं रीत्या रूपाणि भवन्ति। अयं शब्दस्तु स्त्रीलिङ्गे अस्ति, बहुवचने अस्ति। अतः प्रायशः रूपभेदेन अस्य शब्दस्य अप्सरो यक्ष रक्षो गन्धर्भो गन्धर्वकिन्नराः अप्सरस्। लिङ्गत्वात् अग्रे अनविधानात् असमासः। अस्तु। विद्याधरः पुल्लिङ्गे अस्ति, अप्सरस् शब्दस्तु स्त्रीलिङ्गे प्रसिद्धः। तर्हि पश्यन्तु, अस्य व्युत्पत्तिरुच्यते अद्भ्यः सरन्ति। अद्भ्यः नाम जलेभ्यः, एवं खलु? तर्हि कीदृशं तज्जलं तत्तु द्रष्टव्यम्। शब्दकल्पद्रुमकारः किं कथयति अत्र? अप्सर स्वर्वेश्या इति कथयति। शब्दरत्नावली अस्ति, विषये सः बहु न विचारयति। वाचस्पत्यकारः किं कथयति? एकक्षणम्। अप्सरः, अप्सरस्, अप्सरस्, अप्सरा। अप् सम रूपम, सः तु एवं व्युत्पत्तिं करोति, अप्सं रूपम् अस्ति अस्य। अस्तु, एतदनुसारं किञ्चित् आदौ सामान्यं व्युत्पत्तिं पश्यामः, व्युत्पत्तिगतम् अर्थम् अपि चर्चयिष्यामः। पश्यन्तु, अद्भ्यः सरन्ति, सृगतौ गत्यर्थकः धातुः भवति। अद्भ्यः इति अप् इति पकारान्तस्य शब्दस्य पञ्चमी विभक्तेः बहुवचनान्तं भवति, एवं खलु? अप् इति शब्दः नित्यबहुवचनान्तः, जलार्थे च प्रयुज्यते। हम्म। तर्हि जलविशेषस्य प्रपातः ततः गतिं प्राप्नुवन्ति याः ताः अप्सरसः। हम्म। विशेषेण तु द्रष्टव्यम् अत्र, एतद् अप्सः अपशब्दः कस्मिन् अर्थे प्रयुक्तः अस्ति, सामान्यजलार्थे वा अथवा कस्मिन् अर्थे इति चिन्तनीयमस्ति। सरते रसुन् इति औणादिसूत्रं वर्तते, तेन असुन् प्रत्ययः भवति, असुन् एतस्य अस् अवशिष्यते, तर्हि सृ अस्। सार्वधातुकार्धातुकेतनेन धातोः गुणः भवति सर अस्, सरस्। अप् इति पूर्वपदं भवति, अतः अप् सरस् नाम अप् इति पूर्वपदे सति, अथवा अद्भ्यः इति पूर्वपदे सति, अद्भ्यः इत्यत्र मूलशब्दः कः उक्तः? अप् इति उक्तः। तर्हि अप् सृ असुन्, असुन् इत्यस्य अस् अविशेषते, अप् सृ अस्। गुणः जातः सार्वधातुकार्धातुके ऋ स्थाने अर् इति जातं, पूर्णरपरः इति सः सूत्रसाहाय्येन। तर्हि अप् सर् अस् अप्सरस् इति शब्दः सिद्धः भवति। सम्यक्। अनन्तरं अप्सरस् इति सिद्धे ततः अप्सराः, अप्सरसौ, अप्सरसः, एवं रीत्या रूपाणि भवन्ति।
हम्म, तर्हि अत्र जलं न, अप् इति शब्दः वस्तुतः जलार्थे अस्ति, अन्योपि अस्य अर्थः स्यात् वा इति द्रष्टव्यं। तस्मिन् विषये तु किञ्चित् चिन्तनम् अत्र अपेक्षितं स्यात्। अप् एकक्षणम्। अप् शब्दस्य अन्य अर्थः द्रष्टव्यः अस्माभिः। जले इत्युक्तं, परन्तु बह्वपानि तडानि सरसाणि स्वार्थे नैव। भिन्नम् अर्थम् अहं तु न पश्यन् अस्मि। यतः एतत् किमर्थम् अहम् आलोचयन् अस्मि, यदि अप् इति शब्दस्य केऽपि पर्याय अर्थाः अन्येऽपि यदि स्युः, तर्हि अत्र किञ्चित् सङ्गतिं, नाम व्युत्पत्तिगतदृष्ट्या अर्थसङ्गत्यर्थं किञ्चित् साहाय्यं लभ्यते स्म। अथवा कदा क्वचित् पुराणे वा अथवा अन्यत्र वा अप्सरसां गतिः, उत्पत्तिः वा जलात् जाता अस्ति इति कोऽपि प्रसङ्गः यदि स्यात्, तद् अहं न जानामि, द्रष्टव्यं, वाङ्मयः एव तदर्थं द्रष्टव्यः। अत्र व्याख्यात्रा अधिका स्पष्टता न कृता अस्ति। सः साक्षात् उक्तवान् अद्भ्यः सरन्ति, नाम अद्भ्यः इति पञ्चमी अस्ति, नाम जलात् गतिं कुर्वन्ति, जलात् गतिः भवति यासां ताः अप्सरसः इति। परन्तु तत् जलं वस्तुतः यथा लौकिकं जलम् अस्ति तद् स्वीकरणीयं वा किं स्वीकरणीयं वा इति अत्र इतोपि स्पष्टता अपेक्षिता। एषः तु विषयः प्रसिद्धः यत् स्वर्वेश्यार्थे, नाम स्वर्गलोकस्य वेश्या विशेषार्थे अप्सरस् इति शब्दः पठ्यते, परन्तु तत् देवयोनिषु एव एतासामपि अन्तर्भावः अस्ति इति। देवलोके विद्यमानाः नर्तक्यः सुन्दरीविशेषाः वा इति। महोदय, अप्सु निर्मथनादेव रसात् तस्मात् वरस्त्रियः इति अस्ति शब्दकल्पद्रुमे। अप्सरस् इति विषये इति आम्। एकक्षणं पश्यामि महोदय। ऊर्वशी मेनकाद्याः निर्मथनादेव प्राप्तवन्तः वा? अप्सरस अद्भ्यः समुद्रजलेभ्यः सरन्ति। बहुवचनान्त सरन्ति, उद्यन्ति। हम्म, उर्वशी मेन तत् सत्यं, परन्तु अत्र जिज्ञासा सा एव जायते खलु, समुद्रजलेभ्यः। अस्तु, तर्हि स्यात् सः पौराणिकः कल्पनालोकः एव स्यात् कश्चन। तर्हि देवलोकेऽपि कोऽपि समुद्रः स्यात्, तस्मात् समुद्रात् समुद्रजलानि यानि सन्ति तेभ्यः समुद्रजलेभ्यः गतिं सरन्ति, नाम गतिं प्राप्नुवन्ति। सृगतौ इति धातुः अस्ति खलु, गतिं प्राप्नुवन्ति याः ताः अप्सरसः इति ऐतिह्यम् अत्र द्रष्टव्यं, पौराणिकम् ऐतिह्यमेव अत्र समुद्रमथने एव ते उद्भवन्ति। किं किम् अन्यः? समुद्रमथने यत् जातं, समुद्रमथनं यत् जातं तस्मात् तत्र अप्सरसः अपि निर्गताः वा? आम् आम् महोदय। ओ तथा वा, तथा कथा अस्ति वा, अहं न जानामि। तर्हि तु अप्सु निर्मथनादेव रसात् तस्मात् वरस्त्रियः इति अस्ति। एवं वा, तर्हि स्यात्, नाम मेनका ये सर्वे तत्र ततः ओ एव हा, तर्हि युज्यते, परामर्शम्। तर्हि युज्यते, तदेव पौराणिकदृष्टान्तमेव अस्ति तर्हि तु। तर्हि समुद्र, मेनका, रंभा, उर्वशी, तिलोत्तमा, सुकेशी, मंजुघोषा, हा हा, अप्सरसः, घृताची, अनन्तरं मंजुघोषाद्याः, सुकेशी मंजुघोषाद्याः कथ्यन्ते अप्सरसो बुधैः। एवं वा, हा हा। एतद्विवरणं कुत्र अस्ति मान्यः? अभिधानरत्नमाला। अच्छा अच्छा, तत्र अस्ति वा, सम्यक् सम्यक्। हा, तर्हि सम्यक् एव आयातः अर्थः सः एव, नाम पौराणिकदृष्टान्तानुसारेण समुद्रमन्थनवेलायां निर्गतानि यानि बहूनि वस्तूनि, तेषु वस्तुषु इमाः अपि तर्हि अन्यतमाः। अत एव तत्र यथा कल्पद्रुमकारेण उक्तं खलु, अप्सु निर्मथनादेव रसात्, निर्मथनात् रसात्, तस्मात् इमाः अपि निर्गताः इति कृत्वा अप्सरसः इमाः। अस्तु, तर्हि सङ्गति भवति। धन्यवादः। एवं, महोदय, अत्र पुल्लिङ्ग स्त्रीलिङ्ग विषये किञ्चित् वदतु। विद्याधरः इति पुल्लिङ्गे अस्ति। हा हा, तदेव विद्याधर इति पुल्लिङ्गे अस्ति, पुनः
अप्सरो अप्सरो इति अस्ति। यक्ष रक्षो गन्धर्व किन्नरा इति समस्तपदमस्ति अग्रिमम्। तर्हि अतः अत्र पश्यन्तु, इदानीं यक्षशब्दः यः अस्ति सः पुल्लिङ्गे अस्ति, रक्षशब्दः नपुंसकलिङ्गे अस्ति, रक्षः रक्षसि रक्षांसि। गन्धर्वशब्दः पुल्लिङ्गे अस्ति, किन्नरशब्दः अपि पुल्लिङ्गे अस्ति। तथा चेत् अत्र लिङ्गनिर्णयः कथं करणीयः इति अस्ति अधुना अत्र चिन्तनीयम्। व्याख्याता किमपि कथयति वा? गोपनीयं सुकन्यस्य अनिमः पक्षिरकं च नैव। आरम्भे सः किञ्चित् वदति, किं कथयति पश्यन्तु। विद्याधरः अप्सरः, विद्याधरो अप्सरो इति पाठः। नाम केचन क्वचित् सः पाठमेवं दृष्टवान्, विद्याधराप्सरो यक्षरक्षो गन्धर्वकिन्नराः इति पाठं दृष्टवान्। तर्हि सः वदति तथा पाठः नास्ति, विद्याधरो अप्सरो इत्येवं रीत्या पाठः अस्ति। तस्मात् अनन्तरं किम् अस्ति? भिन्नलिङ्गत्वात् तद् भिन्नलिङ्गत्वात् अग्रे अनभिधानात् असमासः। नाम प्रकृते विद्याधरशब्दस्य भिन्नलिङ्गम् अस्ति, अग्रे विद्यमानस्य शब्दस्य भिन्नलिङ्गम् अस्ति। अतः अग्रे लिङ्गस्य अभिधानं न कृतम् अस्ति शब्दानां। विद्याधर नाम यदि समस्तपदमेव स्वीक्रियते अत्र, तर्हि समस्तपदं तु अन्ते अस्ति किन्नरशब्दः, तस्य पुल्लिङ्गता वर्तते। अन्तः विद्यमानानां शब्दानाम् अत्र लिङ्गस्य अनभिधानम् अस्ति, लिङ्गस्य अभिधानं न कृतमस्ति, लिङ्गनिर्देशः न कृतः अस्ति। अतः स्पष्टतार्थम् अत्र विद्याधरः इति भिन्नं पदं स्वीकरणीयं, रूपभेदेन, प्रायशो रूपभेदेन इत्युक्तं खलु। पुल्लिङ्गे एषः शब्दः भवति इति निर्णयः कर्तव्यः इति ग्रन्थकारस्य अभिप्रायः। परन्तु अत्र इदानीं जिज्ञासा अस्ति, इदानीम् अप्सरस् शब्दः तु प्रसिद्धः स्त्रीलिङ्गे अस्ति खलु, न वा? पुनः एषः यक्ष इति शब्दः अस्ति, सः पुल्लिङ्गे अस्ति, एवं खलु? ततश्च रक्षस् शब्दः भवति सकारान्तः, सः नपुंसकलिङ्गे भवति, रक्षः रक्षसि रक्षांसि। गन्धर्वशब्दः पुल्लिङ्गे अस्ति, सम्यक्। अपि च किन्नरशब्दः अपि पुल्लिङ्गे अस्ति। इन्द्रस्य दरबारे षड्विंशतिः अप्सरा अस्ति। भवेयुः भवेयुः, ताः तु भवेयुः, अत्र भिन्ना चर्चा आरब्धा अस्ति। तत्तु उत्तमं महोदय, धन्यवादः। इन्द्रस्य सविधे षड्विंशतिः सन्ति वा कति सन्ति, भवेयुः, सम्यक्। परन्तु अत्र लिङ्गनिर्णयः कथं करणीयः इति महोदया प्रश्नं पृष्टवती खलु। तर्हि यावत् अहं चिन्तयामि, ये हाँ जी वदन्तु। मराठी आपल्या इच्छेप्रमाणे रूप धारण करण्याची विद्या अवगत होती, तो लिंग परिवर्तन शक्य अस्ति। मराठी में मेरे को समझ नहीं आया, आप हिंदी बोल सकते हैं तो बोलिए। हिंदी में ऐसा है, उनके इच्छा अनुसार उनको जो चाहिए वो रूप मिलता था। हाँ हाँ, सो दे कैन चेंज देयर जेंडर आल्सो, आई थिंक। हाँ वो तो है, वो तो है, परंतु हाँ जो लिंग के निर्धारण के लिए प्रतिज्ञा करके आए हैं ना ग्रंथकार, क्या, हाँ, ये देखिए मैं बताता हूँ आपको। हमने देखा था ना स्टार्टिंग में, देखिए प्रायशो रूप भेदेन प्राय रूप में। साहचर्याच कुत्रचित स्त्री नपुंसक, हाँ, परंतु इसमें ये सभी विषय नित्य नहीं है। अहम सर्वेषां कृते तद् बोधयितुम् इच्छामि, पूर्वमपि मया उक्तम्। लिंग निर्धारण प्रकारः यः उक्तः अस्ति अमरकोशकारेण आरम्भे, सः नित्यः नास्ति। कुतः नित्यः नास्ति इति चेत् अत एव सः प्रायशः इति उक्तवान्। प्रायशः इत्यस्य को अर्थः? नाम अधिकतया तथा अस्ति, परन्तु तथैव अस्ति इति नास्ति। अतः एतेन किं ज्ञायते? एतेन इदं ज्ञायते यत् अस्माभिः शब्दानां लिङ्गज्ञानं परम्परया अपि करणीयं भवति। अथवा अमरकोशकारेण अप्सरस् शब्दः अन्यत्र उक्तः अस्ति वा इत्यत्रापि काचित् दृष्टिः करणीया मान्यः।
एकक्षणं तदपि पश्यामः अमरकोशकारस्य। अहम् अष्टाध्यायी.com मध्ये अमरकोशः अपि अस्ति वा मान्यः कैश्चित् दृष्टो वा? अस्ति अमरकोशे अस्ति न? अस्ति वा अस्ति तर्हि महोदय। एकक्षणं तर्हि अस्ति तत्रैव अस्ति तत्रैव पश्यामः पश्यन्तु अस्ति। उपरि गच्छ शिलाधातुवर्णं मुखपृष्ठं प्रति कोशान्वेषः इत्यत्र अस्ति वा? नास्ति। शब्द शब्दमध्ये अस्ति वा? हा हा एकक्षणं शब्दपाठः इत्यत्र अस्ति वा? आम्। तर्हि अप्सर अप्सर सकार न न अत्र तु भिन्नतया तेन अच्छा तर्हि अत्र अमरकोशः कुत्र दत्तः अस्ति अत्र महोदय? अत्र क्लिक् कृतवान्। शब्दपाठे ये ये शब्दाः सन्ति अमरकोशस्य हा अत्र पश्यन्तु अमरकोशादेव स्वीकृत्य कृतमस्ति। इन्फार्मेशन् तत् सम्यक् सम्यक् महोदय तत्र रैट् सैड् मध्ये अन्यप्रकल्पः अस्ति इन्फो इति अस्ति खलु। तत्र तदेव न हा हा तदपि अस्ति अन्यत्र तत्रापि अस्ति अन्यत्र कोशान्वेषणानन्तरं तत् अमरकोशः इति प्रकल्पः अस्ति रैट् सैड् इति मध्ये तत्र पुल् डौन् हा कोशान्वेषणानन्तरं हा तस्मात् कोशान्वेषणानन्तरं कोशान्वेषः अधोभागे अस्ति महोदय हा हा अमरकोशः अमरकोशः हा तत्र अत्र अस्ति सम्यक् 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 ओह् अत्र तु सर्वम् अस्ति पुनश्च नामलिङ्गानुशासनम् इति नाम। ओह् अत्र तु सर्वं सिद्धम् अस्ति नाम एतत् मम दृष्टौ एव नागतम् तर्हि एकक्षणं वयम् अत्रैव साक्षात् गत्वा सर्च् कुर्मः चेत् आगच्छेत् वा? अप्सर अप्सः इति अप्सर इति करोमि अप्सरस् हा अप्सरः हा एतद् सामान्यतया व्युत्पत्तिः दर्शिता। श्लोके पश्यतु महोदय तत्र श्लोके अस्ति किल तत्र नित्यबहुवचन ओके एतत् तु किमपि अस्तु नास्ति। किमिति महोदय? श्लोकम् अस्ति किल तत्र श्लोके नित्यबहुवचनान्तशब्दः इति लिखितम् अतः तत्र नित्यबहुवचनान्तशब्दः इति मत्वा तत्र तस्य लिङ्गस्य निर्धारणं कर्तुम् इच्छामः वा इति अपि अस्ति वा? न नैव नैव नित्य बहु वचनेन नित्य किमर्थं नित्यस्त्रीलिङ्गः मम विवक्षा अस्ति नित्यस्त्रीलिङ्गशब्दः अस्ति इति कारणात् तस्य विवक्षा अपि कर्तुम् इच्छामः वा इति अस्ति। नैव नैव अत्र पश्यन्तु एतत् श्लोकं दृष्ट्वा कथं ज्ञायते नित्यस्त्रीलिङ्गः एषः शब्दः? अन्ते तु किन्नराः पुल्लिङ्गवत् दृश्यते। अतएव सत्यं सत्यं अतएव अहमत्र किं वदन् अस्मि तर्हि अहं चिन्तयामि अप्सरशब्दः अत्रैव ग्रन्थकारेण उक्तः अस्ति प्रायः अन्यत्र न उक्तः अस्ति। एकक्षणं पुस्तकमपि पश्यामः भवन्तः अपि कन्फर्म् कुर्वन्तु अमरकोशे अप्सरशब्दः एकत्रैव अस्ति खलु। तदनन्तरम् अहमत्र सिद्धान्तं वदिष्यामि मम बुद्ध्यनुसारं यदस्ति। अप् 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 महोदय तत्र अमरकोशे 1.1.12 इति अस्ति खलु तत्र लिखितमस्ति साक्षात् लिखितमस्ति यत्र वयं पठन्तः स्मः तत्र वा? न न महोदय अष्टाध्यायी.com इत्यत्र अमरकोश इत्यत्र गच्छतु तत्र 1.1.11 इति अस्ति श्लोके लिखितमस्ति तत्र एकक्षणं मान्यः पश्यामि आगच्छामि अप्सरस् किञ्चिदहमपि पुस्तकम् असुरा दैत्य दैत्येव हा 1150 असुरा दैत्य 152 दैत्येव नुजेन्द्र 62 दानवः शुक्रशिष्यादिवि सुतः यस् यस् 1152 एकक्षणं दर्शयामि 1152 तत्रापि तत् 1111 महोदय 1111 1111 मध्ये तु वयं पठन्तः एव स्मः वदे खलु। पठन्तः स्मः किल? तत्तु वयं न पठन्तः एव न स्मः। अष्टाध्यायी.com इत्यत्र अमरकोश इत्यत्र महोदय एकक्षणम् 1152 अपि एकवारं पश्यामि तत्रापि आगच्छामि यत्र भवती वदति अस्ति 1148 52 तत्र लिखितं महोदय तत्र स्त्रियां बहुषु अप्सरसः इति लिखितं श्लोके 62 1162 1162 मध्ये वा? आम् 62 तत्र एकक्षणं 62 पश्यन् अस्मि। किमस्ति तत्र 1162 तु श्लोकः अस्ति एकवारं दर्शयति वा महोदय अमरकोश अष्टाध्यायी दर्शयति 52 मध्ये किमपि लब्धं महोदय 62 स्त्रियां इत्यत्र बहुष्वप्सरसः 1162 स्वर्वेश्या उर्वशी मुखाः यस्
1152 अस्ति श्लोकः एकक्षणं तत्र अमरकोशे मध्ये तत्र तु अष्टाध्यायी मध्ये तु 62 दर्शितं न 52 एकवारम्। अस्ति तद् मम सविधे पुस्तके एवं वा? अस्तु अत्र प्रायः अत्र पश्यन्तु दर्शयामि 52 वा 62 वा पश्यतु महोदय। 1152 पुस्तके संख्यादोषः स्यात् 62 पश्यतु महोदय, 62 पश्यतु। ह? तत् दोषः अस्ति, प्रायः अत्र दोषः वा पुस्तके दोषः वा इति न, परन्तु 62 62 पश्यतु। तत् हा द्वितीय अत्र स्त्रियां बहुष्वप्सरसः यस् इदानीम् आगच्छामः स्त्रियां बहुषु अप्सरसः तर्हि अप्सरस् शब्दस्य एकवचनं न भवति इति वा बहुवचनान्त नित्य बहुवचनान्तशब्दः अस्ति वा? ओहो हा तर्हि अप्सरा इति आकारान्तः इतोपि अन्यः शब्दः अस्ति कोऽपि वा मी अप्सरः इति मीनः इति आसीत् खलु मीनः वा कोशे मीनार्थे वा भवान् एव दर्शितवान् मीन कुत्र मीनार्थे अहं दर्शितवान् क्षणमेकम् वयं तु यत्र पठन्तः स्मः तत्र तु देवयोन्यर्थे प्रचलति खलु वार्ता आम् आम् अत्र पश्यतु विद्याधरोऽप्सरो यक्ष रक्षो गन्धर्वकिन्नर अत्र अप्सरस् शब्दः अस्ति मूलतः एवं खलु यः अधुनैव अस्माभिः व्युत्पादितः इदानीं प्रश्नः अप्सरस् ओ सरो इति कथं भवति तदेव वदन्नस्मि खलु अप्सरस् प्लस् यक्ष अत्र हसि च अप्स सूत्रं भवति तेन हसि च इत्यनेन र स्थाने रु भवति अप्सररु य क्षन्तव्यः अनन्तरं उ ससजोषोरुः इत्यनेन स स्थाने रु भवति अप्सररु रु यक्ष पुनः हसि च इत्यनेन उत्वं भवति अप्सर उ यक्ष आदुगुण इत्यनेन गुणः भवति अप्सरो यक्ष एवं रीत्या भवति सम्यक् रक्षस् इत्यत्रापि तथैव जातमस्ति रक्षस् गन्धर्व रक्षो गन्धर्व इत्यत्रापि तथैव अस्ति इदानीं विषयः एषः अस्ति यथा भवत्याः प्रश्नस्य उत्तरं प्रति आगच्छामि अप्सरस् शब्दस्य लिङ्गं कथं ज्ञातव्यम् इति खलु भवत्याः आसीत् तर्हि यदि अत्र भ्रान्तिः अस्ति अत्र प्रायशः रूपभेदेन इत्यादि नियमः अत्र सङ्गतः न भवति तर्हि तत्र उपायद्वयं करणीयं प्रथमः उपायः अमरकोशे सः शब्दः अन्यत्र उक्तः भवति यथा अधुनैव तत्र अष्टाध्यायी.com मध्ये दर्शितं खलु स्त्रियां नित्यबहुवचन बहुष्वप्सरसः अत्र साक्षात् लिङ्गनिर्देशः कृतः एव अस्ति स्त्रीलिङ्गे तर्हि अन्यस्मिन् स्थाने गत्वा सः द्वाषष्टितमे श्लोके तत्र लिङ्गनिर्देशं कृतवान् अस्ति अतः तत्र वयं लिङ्गं तत्र दृष्ट्वा जानीमः आम् यदि तथा अन्यत्रापि लिङ्गं यदि नोक्तं वर्तते तर्हि तत्र तु रूपभेदेन इत्यादयः विषयाः भवन्ति रूपभेदेन इत्यादयः विषयाः अपि तत्र यदि न स्युः तर्हि परम्परया एव अस्माभिः लिङ्गनिर्देशः तत्र ज्ञातव्यः भवति परन्तु परम्परा नाम तथा न स्यात् अहं चिन्तयामि अमरकोशे लिखितानां शब्दानां सर्वेषामपि लिङ्गनिर्देशः कृतः अस्ति ग्रन्थकोशकारेण परन्तु तद् भवितुमर्हति यत् क्वचित् तस्य समासदृष्ट्या तस्य साक्षात् लिङ्गनिर्देशः न कृतः अस्ति चेदपि अन्यत्र लिङ्गनिर्देशः कृतः भवति यथा अप्सरशब्दविषये अन्यत्र लिङ्गनिर्देशः अस्माभिः कृतः दृष्टः एव एवं यक्षशब्दः अस्ति सः शब्दः पुल्लिङ्गे अस्ति तर्हि अस्य लिङ्गनिर्णयम् अत्र वयं कथं कुर्मः इदानीं पश्यतु रक्षस शब्दः तु अग्रे नपुंसकलिङ्गे अस्ति रक्षस शब्दः अप्सरस् इति स्त्रीलिङ्गे अस्ति तर्हि अत्र अस्माभिः तदेव द्रष्टव्यं किम् अमरकोशकारेण यक्षशब्दः कुत्रचित् अन्यत्र अपि उक्तः अस्ति वा इति यदि अन्यत्र उक्तः अस्ति तर्हि तत्र वयं तस्य लिङ्गविषये ततः ज्ञानं प्राप्नुमः यदि न तर्हि तु अस्य किमपि उपायान्तरमेव अस्माभिः द्रष्टव्यं स्यात् एकवारं पश्यामः अत्र यक्षशब्दं टैप् कुर्मः चेत् किम् आगच्छेत् यक्ष देवयोनि हा कुबेरार्थे पुल्लिङ्गे अपि अस्ति एतदस्ति 1184 तत्र अस्य पुल्लिङ्गता कथं ज्ञायमाना अस्ति पश्यामः यक्षैक कपिल यक्षैक कपिङ्ग
कपिङ्गैल कपिङ्गैल विलशी पुण्यजनेश्वराः किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः यक्षैकपिङ्गैल विलशीपदपुण्यजनेश्वराः इति के सन्ति एते एकपिङ्ग अच्छा यक्ष एकपिङ्ग ऐलविल श्रीपद पुण्यजनेश्वर एककुण्डल एते सन्ति तर्हि अत्र तु अ, साहचर्येण यक्षशब्दस्य पुल्लिङ्गता ज्ञायमाना अस्ति 84 चतुरशीतितमे श्लोके तर्हि अन्यत्र यक्षशब्दः पुल्लिङ्गे उक्तः वर्तते तर्हि पुल्लिङ्गपरतया अस्य प्रसिद्धिः अस्ति इति कारणतः अत्रापि अस्य पुल्लिङ्गतया वयं निर्देशम् अवगन्तुं शक्नुमः कुत्र अस्मिन् श्लोके यक्ष रक्षो गन्धर्वकिन्नराः इत्यत्र सम्यक् हाँ रक्षस शब्दः अस्ति सः नपुंसकलिङ्गे अस्ति तदर्थमपि सः उपायः तर्हि आश्रयितुं शक्यते रक्षस् देवयोनि इत्यत्र अपि च राक्षसेषु अपि पठितमस्ति अत्र पश्यन्तु हाँ या तु राक्षसी अत्र रूपभेदेन अस्य लिङ्गं स्पष्टं जायमानम् अस्ति या तु रक्षसी क्षन्तव्ये यातुश्च रक्षश्च या तु रक्षसी द्वन्द्वः अस्ति द्वन्द्वे एकः नियमः अस्ति पाणिनीयशास्त्रे कः नियमः अस्ति स्त्रीलिङ्गे भवेत् संस्थपदम् नैव नैव नैव। पुल्लिङ्गे एव नपुंसकलिङ्गे एव अस्ति यातुश्च रक्षश्च यातु रक्षसी तत्र पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्युच्यते अर्थात् द्वन्द्वसमासः हरि ओम् द्वन्द्वसमासः किल तत्र आम् अन्तिमशब्दस्य लिङ्गः भवति आम् परशब्दस्य यल्लिङ्गं वर्तते तदेव हा लिङ्गं सत्यं भवति सत्यं अतः हा रक्षसी रक्षसशब्द रक्षः रक्षसी रक्षांसि अतः अत्र दृष्ट्वा वयं निर्णयं कर्तुं शक्नुमः आम् रक्षसशब्दः नपुंसकलिङ्गे हा? एव गन्धर्वशब्दः अस्ति तस्य अपि निश्चयेन अन्यत्र कदाचित् उल्लेखः कृतः स्यादेव इति चिन्तयामि अहं। गन्धर्वः इति अस्ति तर्हि अमरकोशे पश्यन्तु बहुषु स्थानेषु अस्ति देवयोनि विषये तु अस्ति एव अत्र पुनः अत्र किं गन्धर्वास्त्रिदिवौकसां हा हा हुश्च गन्धर्व मृगभेदः पुल्लिङ्गे अपि अस्ति अत्र अत्र तु पश्यन्तु गन्धर्वो शर्वो रामः श्रमरो गवयः शशः इति रूपभेदेन प्रायशः रूपभेदेन अत्र लिङ्गनिर्णयः कृतः वर्तते देवगायकार्थे हा हा हुश्चैव माद्याः त्रिदिवौकसाम् अत्रापि रूपभेदेन गन्धर्वाः रामाः इति पुल्लिङ्गता वर्तते अतः अस्य निर्णयः तथा करणीयः किन्नराः अन्ते तु साक्षात् उक्तमेव तस्मिन् श्लोके कस्मिन् श्लोके अत्र पश्यन् किन्नराः इत्यत्र अतः अत्र तु एतद् भविष्यति एव नाम रूप भेदेनैव अस्यापि लिङ्गनिर्णयः करणीयः इति अतः यथा विजयलक्ष्मीवर्या अत्र लिङ्गविषये जिज्ञासां कृतवती तत्र अहम् अस्मिन्नेव निर्णये प्राप्तः अधुना यत् सः शब्दः निश्चयेन तस्य लिङ्गं स्थानान्तरे नाम तस्मिन्नेव स्थाने ज्ञातुं शक्यते इति कदाचित् यदि संशयः अस्ति तर्हि स्थानान्तरे नाम अमरकोशे क्वचित् अन्यस्मिन् वर्गे अन्यस्मिन् श्लोके वा तस्य लिङ्गनिर्णयः निश्चयेन कृतः भवति तर्हि तद्दृष्ट्वा अस्माभिः तत्र लिङ्गनिर्णयः करणीयः यदि तस्य तस्मिन्नेव स्थाने विशेषेण लिङ्गकथनं न कृतम् अस्ति तर्हि मान्यः खलु लक्ष्मीजी विजयलक्ष्मीजी सोरि अस्तु अस्तु पश्यामः इदानीम् अग्रे वयं कुत्र आस्म तर्हि हा एकः अर्थः भवद्भिः ज्ञापितः धन्यवादः यत् समुद्रमन्थनवेलायां तत्र निर्मथनात् इमाः अपि निर्गताः इति कारणात् तथा अत्र व्युत्पत्तिः क्रियते अभ्यः सरन्ति इति सम्यक् अग्रे पश्यामः यक्षशब्दः अस्ति यक्षपूजायाम् इति धातुरेव अस्ति यक्ष्यते पूज्यते इति धातोः अकर्तृचकारके संज्ञायाम् इति न कर्मणि घञ् प्रत्ययः भवति तर्हि यक्षधातु घञ् घञः अ अवशिष्यते यक्ष यक्ष विभक्तिकार्यं कुर्मः यक्षः इति रूपं सिद्धं भवति देवानामेव योनिविशेषः एषः अपि महाभारते प्रसङ्गः आगच्छति खलु युधिष्ठिरस्य कृते प्रश्नान् कृतवान् यक्षः तद् एतेपि देवभूताः देवेषु अन्तर्भवन्ति रक्षांसि अपि देवविशेषाः एव भवन्ति पश्यन्तु कथं भवन्ति पश्यामः यद्यपि रक्षस् दैत्याः भवन्ति तथापि एकक्षणं यक्षशब्दस्य अन्यापि एका व्युत्पत्तिः अस्ति रुचिकरी अस्ति पश्यन्तु वदामि घञ् एका व्युत्पत्तिः जाता खलु
यक्षो गुह्यकमात्रे च गुह्यकाधीश्वरेऽपि च इत्यपि अर्थः दृश्यते। गुह्यकमात्रे गुह्यकविशेषार्थे अथवा गुह्यकाधीश्वरे अर्थे अपि अस्य अर्थः दृश्यते। तर्हि गुह्यकशब्दस्य कः अर्थः? एकक्षणं। गुह्यकः इति अस्ति। सीक्रेट् इति वा? सीक्रेट् इति अस्ति वा? यः गोपयति बहु, तथा किमपि न वदति, न बहुत्र न प्रकटयति। गुः संवरणे इति धातोः निष्पन्नः एषः शब्दः। गूहति निधिं धनविशेषं च रक्षति, सः गुह्यकः। अस्तु, अत्र पश्यन्तु, अन्या व्युत्पत्तिः उक्ता अस्ति, इह कामः। इह एतस्य विष्णुः अपि अर्थः भवति, कामः इत्यपि अर्थः भवति, बहवः अर्थाः भवन्ति, भवितुमर्हन्ति। इह अर्थात् कामः। तस्य इव नाम कामदेवस्य इव अक्षिणी नेत्रे, अक्षिणी अर्थात् नेत्रे, अस्य, सः अपि यक्षः भवति। सम्यक्। अथवा इह, इहि अक्षिषु नाम कामः, कामः नाम इच्छा, इह अक्षिषु यस्य इत्यपि व्युत्पत्तिः भवितुमर्हति। सम्यक्। तर्हि इ अक्षि अनयोः समासः भवति। यदा समासं कुर्मः तदा इको यणचि इत्यनेन इ स्थाने य भवति। य अक्षि यक्षि इति जायते, तदनन्तरम् अत्र समासान्तप्रत्ययः भवति। बहुव्रीहौ सख्यक्षणोः स्वाङ्गात् शच् इत्यनेन शच् प्रत्ययः भवति। शचः अ अवशिष्यते। यक्षि अ, पुनः यस्य इति चैत्यनेन इकारस्य लोपः भवति। यक्ष अ यक्षा इति रूपं सिद्धं भवति। सम्यक्। रक्षस शब्दस्य व्युत्पत्तिं पश्यामः। रक्षः, रक्षसि, रक्षांसि, एवं रीत्या रूपाणि भवन्ति। रक्ष्यन्ति एभ्यः नाम एते रक्षां न कुर्वन्ति, परन्तु एभ्यः रक्ष्यन्ति नाम राक्षसेभ्यः रक्षां कुर्वन्ति। के? केऽपि अन्ये देवाः। अतः येभ्यः रक्षा क्रियते तादृशाः ते राक्षसाः अथवा तादृशानि तानि रक्षांसि। तानि अपि देवयोनिषु अन्तर्भूतानि सन्ति। पश्यन्तु, अत्र ऐतिह्यचर्चामपि कुर्मः, आदौ व्युत्पत्तिं पश्यामः। तर्हि रक्षपालने इति धातोः सर्वधातुभ्यः असुन् इत्यनेन असुन् प्रत्ययः क्रियते, असुनः अस् इति अवशिष्यते। सम्यक्। तर्हि रक्षस् क्षन्तव्यं, रक्ष अस् रक्षस् मेलनेन रक्षांसि इति रूपं सिद्धं भवति। रक्षस् इति शब्दः सिद्धः भवति, तस्य तत्र रक्षः, रक्षसि, रक्षांसि इत्यादीनि रूपाणि भवन्ति। तत्र एषोऽपि कथयति, कल्पद्रुमकारः कथयति, रक्षति अस्मात्। रक्षकः कोऽपि अन्यः भवति, देवः वा अथवा अन्यः कोऽपि भवति। अतः यस्मात् रक्षा क्रियते सः रक्षः नाम राक्षसः इत्यर्थः। नपुंसकलिङ्गे परन्तु एषः शब्दः अस्ति। राक्षसशब्दस्तु पुल्लिङ्गे, परन्तु रक्षसशब्दः नपुंसकलिङ्गे। तर्हि देवयोनिषु एतेषामपि परिगणनं कृतम् अस्ति मान्यः। किमर्थम् एतेषां देवयोनिषु परिगणनं कृतम् अस्ति इति तु द्रष्टव्यं, क्वचित् अन्यत्र स्यात् वा, पश्यामः। वाचस्पत्यं रक्ष्यते महोदय, हविः तर्हि अस्मात्। क्षम्यतां, तर्हि द्वयोः प्रातिपदिकं राक्षस्येव अस्ति वा? कयोः द्वयोः नैव। राक्षसशब्दस्य प्रातिपदिकं तु राक्षस इति अकारान्तं। यद्यपि रक्षसशब्दादेव अण इत्यादिकं कृत्वा राक्षसशब्दः अपि सिद्धः भवति, परन्तु अरक्षस् इति भवितुमर्हति वा महोदय? किं किं भवितुमर्हति? अरक्षस्। अरक्षस् वा? आम्, कस्य? रक्षस् इत्यस्य अपोजिट्। हा, तत्तु भवितुमर्हति, तत्तु चिन्ता नास्ति। परन्तु अत्र तु देवयोनिषु अरक्षस् इति नास्ति। देवयोनिषु यस्य वयं पठनं कुर्वन्तः स्मः सः तु रक्षस् इत्येव, नाम राक्षसः इत्येव देवयोनिषु अपि अन्तर्भवति इति भावः। तर्हि अत्र अहम् एतदेव ज्ञातुम् इच्छामि। पश्यन्तु, अस्तु, कन्नडे गिन्नडे सः रावणो नाम नियम। अस्तु, रक्षते। ऐतिह्यं कुत्रचित् अस्ति वा इति, नाम किमर्थम् एते राक्षसाः अपि देवयोनिषु अन्तर्भाव्यन्ते इति भवन्तः यदि किमपि तादृशं किं नाम ऐतिह्यं
पौराणिकप्रसङ्गं यथा समुद्रमन्थनवत् जानन्ति चेत् ममपि ज्ञानवर्धनं कुर्वन्तु अन्यथा भवतु, कदाचित् ज्ञानं भविष्यति चेत् पश्यामः। परन्तु देवयोनिषु एतेषामपि अन्तर्भावः अस्ति। हा, एकः विषयः अग्रे आगमिष्यति, कुत्र प्रायः अग्रिमे श्लोके वयं पठिष्यामः। एकक्षणं तत्र पश्यामि। गुह्यपचारयोनयः अग्रिमश्लोकद्वयमस्ति खलु, अत्र पश्यन्तु। असुरादित्यदेवनुजेन्द्रार्दानवाः शुक्रशिषाः पूर्वदेवाः, यस्, अत्र पश्यन्तु। राक्षसानाम् एकं नाम वयमग्रे पठिष्यामः। पूर्वदेवाः नाम पूर्वं ते देवाः एव भवन्ति, परन्तु दुष्टकर्माणि कृत्वा राक्षसाः जायन्ते। अतः राक्षसानां वयम् अचिरेण अग्रे नामानि पठिष्यामः खलु, असुरादयः। तत्र तेषु नामसु एकं नाम तेषां पूर्वदेवाः इत्यपि अस्ति। यद्यपि तत्र बहुविधरीत्या व्युत्पत्तिप्रकारः अस्ति, तद् वयं विस्तरेण अग्रे पठिष्यामः। परन्तु राक्षसाः नाम तेपि पूर्वदेवाः एव भवन्ति। केनचन कारणेन दुष्टकर्म कृत्वा ते राक्षसत्वं, राक्षयोनिं, राक्षसजन्म प्राप्तवन्तः भवन्ति, परन्तु भवन्ति तेपि देवाः एव। तथापि अहम् एतावन्मात्रेण विवरणेन एव अत्र किमपि दृढतया अत्र ऐतिह्यप्रमाणं दातुं सद्यः असमर्थः अस्मि, यत् किमर्थम् एते राक्षसाः सन्तोपि देवयोनिषु अन्तर्भाव्यन्ते इत्यत्र तु पौराणिकप्रसङ्गः एव कश्चन प्रमाणभूतः कस्माच्चन पुराणाचार्यात् अस्माभिः ज्ञातव्यः स्यात्। मया तु यावत् शक्यं यत्नः कृतः व्याख्यादिषु। अत्र एषः भानुजीदीक्षितोऽपि अस्मिन् विषये तथा विस्तरेण नोक्तवान्। अतः सद्यः भवतु देवयोनिषु रक्षाः रक्षांसि नाम राक्षसाः अपि अन्तर्भवन्ति इति सद्यः भवतु। कदाचित् कोऽपि प्रसङ्गः पुरतः आगच्छति चेत् चिन्तयामि। अस्तु मान्यः। गन्धर्वकिन्नराः तर्हि एतत् शब्दद्वयस्यापि व्युत्पत्तिं पश्यामः। अस्य श्लोकस्य अर्धभागमध्ये पश्यामः, भागार्थम् अग्रिमपाठे पश्यामः। गन्धर्वविषये पश्यन्तु किमस्ति। गन्धं सौरभम् अर्वति इति गन्धर्वः। अत्र गन्ध इति उपपदे सति अर्व धातुः भवति। अर्वगत्यर्थकः उक्तमस्ति खलु। तर्हि गन्धशब्दस्यापि तत्र व्युत्पत्तिः भवितुमर्हति। गन्ध इति धातुः एव अस्ति, तस्मात् पचाद्यच् नन्दिग्रहि पचादिभ्यो लुणिन् चेत्यनेन अच् प्रत्ययं कृत्वा गन्धशब्दः उत्पाद्यते। सौरभं नाम सुगन्धविशेषः उच्यते गन्धः इति। तं गन्धम् अर्वति, प्रसारयति वा अथवा तस्य गन्धस्य गतिं कुर्वन्ति वा, तादृशाः ते गन्धर्वाः, गानपराः ये भवन्ति तादृशाः तेऽपि देवयोनिषु अन्तर्भवन्ति। कर्मण्यण अत्र तु गन्धम् अर्वति इत्यस्मिन् अर्थे गन्ध उपपदे सति अवधातोः अण् प्रत्ययः क्रियते। अर्वधातोः तर्हि स्थितिः जायते गन्ध अर्व। तर्हि वस्तुतः अकस्सवर्णदीर्घ इत्यनेन सवर्णदीर्घेण भाव्यं खलु, परन्तु तथा न। अत्र शकन्ध्वादिषु पररूपं वाच्यम् इत्यनेन वार्तिकेन पररूपं भवति। गन्ध अर्व। गन्ध इत्यत्र धकारोत्तरवर्ती यः अकारः, अर्व इत्यत्र च यः अकारः, अनयोः द्वयोः अकारयोः स्थाने अकारः इत्येव आदेशः भवति। अतः गन्धर्व इति रूपं सिद्धं भवति। सम्यक्। किन्नरशब्दस्यापि व्युत्पत्तिमेकां पश्यामः। अश्वमुखत्वात् कुत्सिताः नराः। नाम अश्वमुखवत् मुखं भवति अथवा अश्व मुखमेव येषां मुखं भवति तादृशाः कुत्सिताः नराः। तर्हि किम् अपि च नर, अनयोः द्वयोः अत्र समासः कृतः भवति मान्यः। किम् इति शब्दः निन्दार्थे अपि प्रयुज्यते। किं क्षेपे इति समासः। तर्हि निन्दार्थे यः किं शब्दः अस्ति तस्य नर इत्यनेन समासः भवति। किन्नरः। तर्हि तत्र नरशब्दे नृ धातोः अच् प्रत्ययः क्रियते खलु। नरशब्दः साध्यते। नन्दिग्रहि पचादिभिः चैतन्य नरशब्दः साध्यते। नृ धातुः अस्ति प्रायः अस्मिन् गणे। कस्मिन् गणे?
क्रियादिगणे एकवारं तस्य अर्थं विस्मरन् अस्मि, क्षणमुकम्। नृनये अस्तु अस्तु, नयति इति नरः इति व्युत्पत्तिः भवितुमर्हति तर्हि। अस्तु, तर्हि किन्नरशब्दस्य एवं व्युत्पत्तिः ज्ञातव्या। अस्तु मान्य, पिशाचः इत्यतः वयम् अग्रिमे पाठे पठिष्यामः। ओ, पिशाचः अपि देवाः सन्ति, पश्यन्तु। अस्तु, तर्हि पिशाचः देवाः सन्ति चेत् देवयोनिषु अन्तर्भवन्ति। साक्षात् देवाः नास्ति, देवयोनिषु अन्तर्भवन्ति। परन्तु देवयोनयः, अस्तु तर्हि देवयोनयः भिन्नाः, देवाः भिन्नाः इति चिन्तनीयम् प्रायः इत्येव महोदय, वक्तव्यम्। अन्यं चिन्तनमपि अस्ति तत्र। अदिति दिति इत्यस्य राक्षसाः देवाः सन्ति, अतः देवयोनिः कश्यपमहर्षेः पुत्राः सन्ति, ते राक्षसाः देवाः अपि इति कारणात् तत्र देवयोनिः इति वक्तुं शक्नुमः किल। स्यात्, द्रष्टव्यम् अस्मिन् विषये प्रामाणिकं किम्। राक्षसानामपि तत्र देवयोनिः इति वदन्ति इति कारणात् वा इति चिन्तनं जायते। भवितुमर्हति महोदय, इतोपि दृढतरम् ऐतिह्यम् अत्र द्रष्टव्यम् अथवा चिन्तनीयं, कल्पनीयं भवितुमर्हति। अस्तु मान्य, कोऽपि प्रश्नः अस्ति चेत् वदन्तु, अन्यथा तर्हि वयं मङ्गलं कुर्मः अद्य। महोदय, अत्र नवमपाठविषये प्रेषितं वा यूट्यूब् मध्ये? नैव न प्रेषणीयमस्ति, अचिरेण प्रेषयिष्यामः महोदय। तस्य पाठस्य अस्य पाठस्य च उभयोः प्रेषयिष्यामः। अष्टमपाठपर्यन्तमेव अस्ति, अतः एव। नवमस्य दशमस्य च प्रेषयिष्यामः अचिरेण। अस्तु अस्तु, धन्यवादः। अस्तु, तर्हि अस्तु, धन्यवादः भवद्भ्यः सर्वेभ्यः। मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सर्षिये चामृताय च। तर्हि दशमः एषः पाठः सम्पन्नः अद्य। 11 पाठे वयम् अग्रे पुनः पठिष्यामः अग्रिमं विषयमादाय। अस्य श्लोकस्यैव अर्धभागः यः विशिष्टः तमग्रे पठिष्यामः। सर्वेषां धन्यवादः। शुभं भूयात्। नमः। धन्यवादः।